तंत्रयुक्ति प्राचीन भारतीय शोधाभिव्यक्ति पद्धति एतावता व्याख्यानेषु तत्र प्राचीन भारतीय बौद्धिक वातावरणं तत्र तंत्रयुक्तेः स्थानम् अनन्तरं विशिष्य तंत्रयुक्तीनां व्युत्पत्तिः परिचयः इतिहासः इतीमे विषयाः दृष्टाः। तदनन्तरञ्च तंत्रयुक्त्यवगाहनं कृतं सोदाहरणं तत्र विषयवस्तुनिर्माणाय प्रयोजनवद्विषयवस्तुनिर्माणाय तंत्रयुक्तयः 11 तथा च संरचना अपि तत्र परिनिष्ठिता सुष्ठु कथं भवेत् इति विषये 12 तंत्रयुक्तयः। तंत्रयुक्त्या तत्र भाषापरिष्कारः अपि कथं भवति शोधग्रन्थस्य इत्येतदर्थं 9 युक्तयः सोदाहरणं तत्र निरूपिताः। अधुना तंत्रगुणाः तंत्रदोषाः इति विषयः द्रष्टव्यः। तदनन्तरञ्च कार्यसाध्यताः अग्रे एतस्मिन् क्षेत्रे किं कर्तुं शक्यते तंत्रयुक्तीनांच उपयोगः कथं कर्तुं शक्यते इति विषयद्वयम् अवशिष्टं। तत्र उपान्त्यः अयं विषयः तंत्रगुणाः तंत्रदोषाः इति। विशिष्य चरकसंहितायाः विमानस्थानान्तर्गततया तद्व्याख्यानेषु विशिष्य तंत्रगुणानां 19 संख्याकानां विवरणं दृश्यते। तत्रापि वयं द्रष्टुं शक्नुमः 4 तादृशाः तंत्रगुणाः उक्ताः ये तावत् विषयः संरचना भाषा इत्येतान् विषयान् सूचयन्ति। 7 तंत्रगुणाः तादृशाः ये विषयस्य केवलं तत्र सद्गुणाः के ग्रंथस्थ विषयाः समीचीनाः कथं भवितुमर्हन्ति इति विषये वदन्ति। संरचना सौष्ठवं कथम् इति तद्विषये 4 तंत्रगुणाः तथा च भाषा सौष्ठवं यस्मिन् ग्रन्थे वर्तते तादृश भाषा सौष्ठवस्य 4 अंशाः तंत्रगुणत्वेन तत्र सूचिताः सन्ति। तंत्रगुणसरणौ 19 तंत्रगुणसरणौ एवं विषयविभागः अस्माभिः द्रष्टुं शक्यः। तत्र विषयः संरचना भाषा इति एतद्विषये ये 4 तंत्रगुणाः सन्ति नाम विषयसौष्ठवं संरचनासौष्ठवं भाषासौष्ठवम् इत्येतेषां समानतया महत्त्वं यैः तंत्रगुणैः उच्यते ते तंत्रगुणाः 4 आदौ प्रस्तूयन्ते। तत्र भवन्तः द्रष्टुमर्हन्ति सुमहद् इति। एषः ग्रन्थः महान् समग्रः विषयसंरचना भाषासु सम्यक् विकसितः इति सामान्यधारणां जनयति। यः कश्चित् ग्रन्थः स्वीक्रियते ओ समीचीनः ग्रन्थः अयं भाषादृष्ट्या विषयसंरचनादृष्ट्या तथा च तत्र विषयः अपि समीचीनः। उदाहरणार्थं कौटिल्यार्थशास्त्रम् इति वदामः, अष्टाध्यायी इति वदामः, भगवद्गीता इति वदामः। तत्र भाषादृष्ट्यापि संरचनादृष्ट्यापि विषयदृष्ट्यापि महत्त्वम् अस्ति। सुमहत् इति तत्कीर्त्यते। इति सुमहत् इति प्रथमः तंत्रगुणः। द्वितीयः यशस्वी धीरपुरुषसेवितम् इति तंत्रगुणः। स्थिरचित्तैः बुद्धिमद्भिः सेवितः अयं ग्रन्थः संदर्भग्रन्थरूपेण रेफरेन्स् ग्रन्थरूपेण उपयुज्यते इति विषयसंरचना भाषाणां समानः तंत्रगुणः अयं। विषयदृष्ट्यापि अत्र समीचीनाः विषयाः सन्ति इति ये समाजे सफलाः ज्येष्ठाः श्रेष्ठाः भवन्ति
ते एनं ग्रन्थं पठन्ति, अहमहमिकया अन्विष्य एनं ग्रन्थं पठन्ति। विषयदृष्ट्या, संरचनादृष्ट्या, भाषादृष्ट्यापि अत्र उपादेयाः अंशाः सन्ति। मया सर्वदापि अयं सन्दर्भग्रन्थरूपेण, रेफरेन्स् ग्रन्थरूपेण रक्षणीयः इति तथा भावनां जनयति एषः ग्रन्थः इति अयं द्वितीयः तन्त्रगुणः इति परम्परायां परिगण्यते। तृतीयः आप्तजनपूजितम् इति, अयं तृतीयः तन्त्रगुणः। आप्तजनाः तन्नाम शिष्टाः विद्वांसः, तत्तत् क्षेत्रे, व्याकरणं चेत् वैयाकरणाः विद्वांसः, न्यायशास्त्रं चेत् न्यायशास्त्रस्य मूर्धन्याः, एवञ्च मीमांसायां वेदान्ते वा आधुनिकेषु विषयेषु वा ये तस्मिन् शास्त्रे कृतभूरिपरिश्रमाः, तैः अपि अयं ग्रन्थः प्रशंस्यते। तत् आप्तजनपूजितम् इति उच्यते। भाषादृष्ट्या, विषयदृष्ट्या, संरचनादृष्ट्यापि आप्तजनैः तत् अङ्गीक्रियते, पूज्यते चापि इति। पूर्वत्र तावत् ये समाजे यशस्विनः, तत् क्षेत्रविदः इति न, अपि तु ये प्रसिद्धाः पुरुषाः सन्ति, तैः अयं ग्रन्थः सेव्यते इति। आप्तजनपूजितम् इति चेत् तत्तत् क्षेत्रे ये विद्वांसः भवन्ति तेपि एनं ग्रन्थं बहुमन्यन्ते इत्यर्थः। सोऽपि तन्त्रगुणः विषयसंरचनाभाषासु समानः भवति। चतुर्थः तादृशः तन्त्रगुणः त्रिविधशिष्यबुद्धिहितम् इति। शिष्याः त्रिविधाः भवन्ति, मन्दमध्यम उत्तमाः इति। त्रिविधानामपि शिष्याणाम् इदं हितमस्ति इति। केवलम् अत्यन्तं ये बुद्धिमन्तः तैः एव अयं ग्रन्थः पठितुं शक्यते वा इति चेत् तेपि अत्र बहून् उत्तमजनाः ये भवन्ति, उत्तमशिष्याः ये भवन्ति, बुद्धिमन्तः प्रज्ञावन्तः शिष्याः, तेपि अत्र विषयनूतनतां पश्यन्ति। मध्यमबुद्धयः अपि तत्र ग्रन्थाध्ययने सौकर्यम् अनुभवन्ति। ये अत्यन्तं तत्र मन्दमेव प्रवर्तन्ते तेषामपि अयं ग्रन्थः मयापि पठनीयः, इतः मयापि ज्ञातव्यमस्ति, ज्ञातुं शक्यते इत्यादिरूपेण रचनं तत् त्रिविधशिष्यबुद्धिहितं। कदाचित् अत्यन्तं बुद्धिमन्तः अत्यन्तसामान्यरचनां तस्यां दिशि अपि न पश्यन्ति, तथा न भवेत्। नाम यः ग्रन्थः त्रयाणामपि समानतया हितः भवति तत् त्रिविधशिष्यबुद्धिहितम् इत्युच्यते। तत्रापि भाषादृष्ट्या, संरचनादृष्ट्या, विषयदृष्ट्यापि त्रिविधानामपि शिष्याणां हितं जनयति, बोधं जनयति। तत् त्रिविधशिष्यबुद्धिहितम् इत्युच्यते। अधुना विषयः सद्विषयवान् ग्रन्थः इति विषये सप्ततन्त्रगुणाः उच्यन्ते। तत्र चरकसंहिता अन्तर्गतः एव अयं विषयः। तदुच्यते अर्थबहुलम् इति तन्त्रगुणः। अर्थबहुलम् इति तन्त्रगुणः अर्थैः समृद्धः ग्रन्थः, अल्पशब्देषु बह्वर्थप्रकाशनमस्ति इति। अतः तत्र कश्चन एव विषयः, नाम विषयः अधिकः न, किन्तु तस्य विस्तारः महान् तथा नास्ति। ज्ञातव्याः नैके विषयाः तस्मिन् ग्रन्थे प्रतिपादिताः इति। एवम् अग्रिमः तन्त्रगुणः अर्थबहुलम् इति। अयं सद्विषयवत्वं सूचयति। अर्थैः समृद्धः ग्रन्थः, अल्पशब्देषु बह्वर्थप्रकाशनम् अत्र अस्ति इति। अतः तत्र विषयः न्यूनः, परन्तु तत्र केवलं विस्तारः अधिकः क्रियते इति न। तत्र विषयबाहुल्यं बहु ज्ञातं मया। अल्पकायः अपि ग्रन्थः पठ्यते, किन्तु ततः मया बहु ज्ञातम् इति उच्यते। तर्कसङ्ग्रहः इत्यादि तत्र प्रवेशग्रन्थाः भवन्ति खलु, ते अल्पकायाः दृश्यन्ते, किन्तु तत्र अर्थः समृद्धः अस्ति। एवम् अर्थबहुलम् इति विषयदृष्ट्या एकः तन्त्रगुणः। किञ्च अपगतपुनरुक्तम् इति अपरः विषयदृष्ट्या तन्त्रगुणः।
तन्नाम पुनरुक्तिरहितः लेखकस्य बौद्धिकशुचिता अत्र ज्ञायते। नाम केवलं पृष्ठपूरणं यदि तस्य उद्देश्यं तर्हि पुनः पुनः कथितमेव विषयं कथयति। नैव मया वक्तव्याः नूतनतया प्रतिपादनीयाः नैके विषयाः सन्ति। विषयदौर्भिक्ष्यं नास्ति यस्मिन् तत् तत्र अपगतपुनरुक्तम् इति वक्तुं शक्यते इति। आर्षम् इति अग्रिमः तन्त्रगुणः ऋषिभिः निर्दिष्टपरम्परानुसारं रचितः, परम्परासम्मतत्वं धारयति इति। तन्नाम ऋषयः येन मार्गेण तत्र विचारान् आरब्धवन्तः तदविरुद्धतया, तत्पूरकतया, तत्पोषकतया परम्परायाः अग्रे अनुवर्तनदृष्ट्या रचितं, न तु स्वपरम्परा विरोधी इति। तस्मात् नूतनाः विचाराः अवश्यमेव प्रस्तोतुं शक्याः, परन्तु पूर्वजानां तत्र आदरपुरस्सरं तैः यया दिशा तत्र विचारः मार्गः प्रकटितः तदग्रे विचारः नेतव्यः इति आर्षम् इति उच्यते। सोऽपि तन्त्रगुणत्वेन मान्यते। यस्मिन् कस्मिन्नपि तत्र आधुनिके अपि क्षेत्रे केचन तत्क्षेत्रप्रवर्तकाः ऋषितुल्याः भवन्ति। तेषां केवलं विरोधः करणीयः इति कृत्वा विरोधः न कर्तव्यः। ऋषितुल्यानां विज्ञानिनां मतं मनसि निधाय तदनुगुणं तत्र परिष्काराः अथवा तत्र विषययोजनं कर्तुं शक्यते, येन तत्र विषयस्य अनुस्यूतता पालयितुं शक्यते। किञ्च पूर्वतनविचाराणामपि सम्यक् ग्रहणं तत् पठितॄणां कर्तुं शक्यते। ओं महती परम्परा काचिदस्ति इति तत्र प्रवेष्टुं जनानां तत्र अभिरुचिः, पूर्वतनानां विषये प्रवेष्टुं विषयं ज्ञातुं तत्र मार्गः प्रशस्तः कर्तुं शक्यते। किञ्च तत्र अपरः तन्त्रगुणः विषयदृष्ट्या अस्ति स्वाधारम् इति। दृढप्रमाणाधारितः ग्रन्थः इति। नाम प्रत्यक्षम्, अनुमानम्, आगमः, शब्दः, उपमानम्, अर्थापत्तिः, अनुपलब्धिः, ऐतिह्यम् इत्येवं प्रमाणानि नैकानि। अतः नामूलं लिख्यते किञ्चिदिति उक्तप्रकारेण यदुच्यते तत् सप्रमाणमेव उच्यते इति। अनेन इदं ज्ञायते यत् भारतीयपरम्परायां भारतीयज्ञानपरम्पराग्रन्थाः स्वाधारत्वं तत्र बहु मन्यन्ते। तस्मात् कारणात् एविडेन्स् बेस्ड् इति उच्यते। तस्मात् तत् ग्रन्थः स्वाधारम् इति तन्त्रगुणभूषितः भवेत् इति। किञ्च तत्र वयम् इतोपि तन्त्रगुणान् पश्यामः। अर्थतत्त्वविनिश्चयप्रधानम् इत्यस्ति। तन्नाम विषयस्य वास्तविकरूपं गम्भीरतया अन्विष्य निश्चयेन प्रतिपादयति। नाम योऽयम् अस्य ग्रन्थस्य प्रमेयभूतः तद्विषये अवधानं, तद्विषये निर्णयं, तद्विषयकसिद्धान्तप्रतिष्ठापनं तत्र नैर्भर्यं ग्रन्थे भवेत्। प्रासङ्गिकानां नैकेषां विषयाणां तत्र प्रस्तुत्या प्रयोजनं नास्ति। यदर्थं ग्रन्थः प्रवृत्तः तस्य विषयस्य ये ये अंशाः सम्बद्धाः तेषां निरूपणे नैर्भर्यं प्रदर्शनीयम् इति अर्थतत्त्वनिश्चयप्रधानम् इति। प्रासङ्गिकानां विचाराणां तत्र किञ्चिन् मात्रेण प्रसङ्गस्य उपेक्षा अनर्हत्वम् इति, प्रसक्तस्य उपेक्षा अनर्हत्वम् इति उक्तमस्ति। तथापि उपेक्षा अनर्हत्वं केवलं दर्शनीयं, परन्तु तत्रैव महान् कालः यापनीयः नास्ति। विषयः तादृशः भवेत् इति अयं तन्त्रगुणः स्मारयति। किञ्च लक्षणवत् विषयाणां स्पष्टलक्षणैः सम्यक् परिभाषा प्रदत्ता अस्ति यस्मिन् ग्रन्थे, सः ग्रन्थः लक्षणवान् ग्रन्थः तादृशतन्त्रगुणसम्पन्नः भवति। केवलं प्रतिज्ञामात्रेण विषयाः नोच्यन्ते, अपि तु तत्र लक्षणं प्रदीयते। लक्षणञ्च अतिव्याप्त्यव्याप्त्यसम्भवदोषदूषणरहिततया अस्तीत्यपि तत्र निश्चीयते। एवं लक्षणवत् इत्ययं तन्त्रगुणः। किञ्च अन्तिमः विषयसम्बद्धः तन्त्रगुणः उदाहरणवत् इति। नाम ये च सिद्धान्ताः भवन्ति
तेषां सिद्धान्तानां सुसम्बद्धैः युक्तैः अर्थपूर्णैः उदाहरणैः स्पष्टीकरणम् आवश्यकं। तद्विषये तन्त्रयुक्तिष्वपि उपमानं निदर्शनम् इति युक्तयः सन्ति। तद्वत्वं तन्त्रगुणवत्वम् इति अस्माभिः ज्ञातुं शक्यते। एवं विषयः येभिः सप्तभिः तन्त्रगुणैः भूषितश्चेत् विषयदृष्ट्या तन्त्रगुणवान् अयं ग्रन्थः इति वक्तुं शक्यते। किञ्च तत्र संरचनादृष्ट्या वयं यदि पश्यामः, स्ट्रक्चर् ऑफ द ट्रिटैस्, तत्र के तन्त्रगुणाः भवन्ति इति परिगणितम् इति चेत् सुप्रणीतसूत्रभाष्यक्रमम् इति तन्त्रगुणः अस्ति। तन्नाम सूत्रं भाष्यं संक्षेपेण कथनं, तस्य विस्तारः, तस्य क्रमः पालितः अस्ति इति। नाम आरम्भे प्रतिज्ञायते, यथा कौटिल्य अर्थशास्त्रे सैव क्रमः आदृतः अस्ति, किञ्चित् प्रतिज्ञायते तथा हि इति कृत्वा तस्य विवरणं क्रियते। एवमेव यत्र यत्र संक्षेपतः प्रतिज्ञा क्रियते, विषय उपस्थापनं क्रियते, तस्य विस्तारः तत्र यथासङ्ख्यम् अथवा यथाक्रमं तत्र निरूपणं क्रियते। संक्षेपविस्तारयोः समत्वं दृश्यते, अथवा तत्र अनुस्यूतता अथवा क्रमबद्धता संक्षेपविस्तारयोः भवेत् इति तत् क्रमविषये अस्ति इति कारणेन स्ट्रक्चर् सम्बद्धः अयं तन्त्रगुणः। किञ्च क्रमगतार्थम् इत्यपि विषयाणां क्रमबद्धविवेचनम् इति। अत्रापि क्रमः पूर्वं तत्र संक्षेपविस्तारयोः क्रमः प्रायः उद्देशनिर्देशतन्त्रयुक्त्योः प्रायः पूर्वत्र सुप्रणीतसूत्रभाष्यक्रमम् इत्यत्र स्मरणं युक्तम्। अत्र क्रमगतार्थम् इति उच्यते। तत्र इदं विधानतन्त्रयुक्तिं स्मारयति। तत्र प्रकरणानुपूर्वी विधानम् इति या तन्त्रयुक्तिः उक्ता, सा तन्त्रयुक्तिः यद्यस्ति तर्हि अयं ग्रन्थः क्रमगतार्थः भवति। व्यवस्थिततया ज्ञातात् अज्ञातं प्रति अथवा स्थूलात् सूक्ष्मं प्रति योऽयं क्रमः निश्चितः, तस्य तत्र दृढतया पालनं तत् क्रमगतार्थम् इत्युच्यते। किञ्च सङ्गतार्थम् इति, नाम पूर्वम् उक्तः क्रमः पाल्यते इत्येकं, तस्मिन् क्रमे किञ्चित् चिन्तनमस्ति वा, तत्र क्रमेपि तत्र तार्किकरीत्या अथवा युक्तः सः क्रमः वा इति तत् सङ्गतार्थम् इत्युच्यते। विषयाणां परस्परसम्बद्धता तार्किकरीत्या स्थापिता अस्ति वा, यद्यस्ति सोऽयं ग्रन्थः सङ्गतार्थः तादृशतन्त्रगुणवान् इत्युच्यते। किञ्च असङ्कुलप्रकरणम् इति, नाम तस्यैव कश्चन विस्तारः, नाम परस्परविरुद्धाः विरोधिनः वा अध्यायाः अत्र न दृश्यन्ते। सङ्कुलता नाम सङ्कीर्णता, तत्र येन क्रमेण उक्तं तं क्रमं विरुद्ध्य वा तत्र क्रमस्यैव तत्र अव्यवस्थया वा प्रतिपादनं, तत्र असङ्कुलप्रकरणं तथा नास्ति। तत्र प्रकरणानां तत्र स्पष्टता, तत्र तैलधारावत् तेषां प्रवाहः अस्ति इति चेत् तद् असङ्कुलप्रकरणम् इत्युच्यते। अग्रे भाषादृष्ट्या वयं यदि पश्यामः, पुनः चत्वारः तन्त्रगुणाः भवन्ति। तत्र अनवपतितशब्दम् इति वयं द्रष्टुं शक्नुमः। व्याकरणदृष्ट्या अशुद्धाः अप्रचलिताः भ्रमकारिणः शब्दाः अत्र न सन्ति। तर्हि तादृशाः शुद्धाः साधवः शब्दाः यस्मिन् ग्रन्थे भवन्ति, सः ग्रन्थः अनवपतितशब्दरूपतन्त्रगुणवान् इति निश्चीयते। अकष्टशब्दं, किञ्च अर्थदृष्ट्या अशुद्धाः दुरवगम्याः कर्णकठिनाः च शब्दाः यत्र न प्रयुज्यन्ते तद् अकष्टशब्दम् इत्युच्यते। अतः सरलतया यदि पठनं पाठनं च भवेत्, तत्र शब्दाः उच्चारणसमये दन्तभञ्जनं न कुर्युः। तादृशाः केवलं तत्र शब्दप्रयोगेण पाण्डित्यं प्रदर्शनीयं नास्ति इति अनेन बहु स्पष्टं ज्ञातमस्ति। नाम विचारप्रस्तुत्या केनचित् पाण्डित्यं प्रदर्शयितुं शक्यते, किन्तु तत्र शब्देषु तादृशं काठिन्यं न निधेयम् इति अकष्टशब्दम्
इति एषः तन्त्रगुणः भाषादृष्ट्या स्मारयति। किञ्च पुष्कलाभिधानम् इति उच्यते। तत्र तन्त्रगतशब्दानां तन्नाम शास्त्रगतशब्दानां तत्र पर्यायाणां सिद्धान्तानां च समृद्धं विवेचनम् अत्र दृश्यते। पुष्कल समृद्ध अभिधानं विवरणम् इति यत्र यत्र सन्देहस्पन्दोऽपि न स्यात् तादृशं विवरणं पर्यायसूचनम् इत्यादि यदि क्रियते तत् पुष्कलाभिधानम् इत्युच्यते। अन्तिमः तन्त्रगुणः भाषादृष्ट्या यदि दृश्यते तर्हि आशुप्रबोधकम् इति। अल्पप्रयासेन क्षणेनैव पाठकं तत्त्वं बोधयति इति चेत् सः ग्रन्थः आशुप्रबोधकः, आशुप्रबोधकरूपतन्त्रगुणवान् भाषादृष्ट्या इति। नाम कांश्चन ग्रन्थान् वयं पठितुमेव बहु कष्टमनुभवामः। कदाचित् भाषा सरला परन्तु विषयः गभीरः, अत्यन्तं तत्र विषये सान्द्रता भवति। नाम तदपेक्षया यदि तत्र पठने कदाचित् कांश्चन ग्रन्थान् हस्ते गृह्णीमः तत् पुटानि वेगेन गच्छन्ति। अधुना एव पुस्तकं हस्ते गृहीतं, एतावता एव 50 पुटानि पठितानि, तन्नाम तत्र विषयेषु वयं तत्र आकृष्टाः। तादृशी भाषाशैली, तादृशः शब्दप्रयोगः, तत्र उपस्थापनादि तन्त्राण्यपि तत्र सम्यक् प्रयुक्तानि चेत् ग्रन्थः आशुप्रबोधकः, आकर्षकः भवति। इत्येवम् अयमपि तन्त्रगुणः स्मर्तव्यः भवति। इत्थञ्च 4 तन्त्रगुणाः सर्वान् अंशान् अपि सूचयन्ति। विषयसंरचना भाषादीन् सर्वान् अंशान् सूचयन्ति। 7 तन्त्रगुणाः 4 7 तन्त्रगुणाः विषये स्मारयन्ति। 4 तन्त्रगुणाः संरचनां बोधयन्ति। सत्संरचना कीदृशी इति स्मारयन्ति। 4 तन्त्रगुणाः च तत्र भाषायां तत्र सदंशाः के इति स्मारयन्ति। इत्येवं तन्त्रगुणानां विषये अस्माभिः अवलोकनं कृतम्। अधुना तन्त्रदोषाः द्रष्टव्याः। इमे च तन्त्रदोषाः नाम शास्त्रप्रणयने ये दोषाः भवन्ति ते तन्त्रदोषशब्दवाच्याः भवन्ति। 15 संख्याकाः तन्त्रदोषाः अष्टाङ्गहृदयस्य सर्वाङ्गसुन्दरव्याख्यायां तत्र दृश्यन्ते। ते च तन्त्रदोषाः इत्थं भवन्ति। अत्रापि भाषादृष्ट्या, संरचनादृष्ट्या तथा च तत्र विषयदृष्ट्या विभागः भवितुमर्हति। केचन तन्त्रगुणाः सर्वान् अंशान् सूचयन्ति, केचन तावत् विषयं भाषाञ्च अवगाह्य विचारं प्रस्तुवन्ति इति वयं द्रष्टुं शक्नुमः। तत्र भाषादृष्ट्या 3 तन्त्रदोषाः लक्ष्यन्ते। विषयसंरचना भाषादिसाधारणाः तन्त्रदोषाः 3, संरचनादृष्ट्या 2 तन्त्रदोषौ, विषयस्य दृष्ट्या केवलं 7 तन्त्रदोषाः इत्येवं तत्र 15 तन्त्रदोषाणां तत्र विषयविभागः अस्माभिः द्रष्टुं शक्यः। नाम तन्त्रगुणानां विरोधिनः तन्त्रदोषाः, ततः अपि तन्त्रगुणानां विरुद्धार्थकतया अपि अस्माभिः तन्त्रदोषाः तत एव ग्रहीतुं शक्याः। अत्र तेपि अंशाः भवन्ति, तद्विरोधिनः, तस्य एण्टनिम् इति उच्यते खलु, तद्विरोधिनः अंशाः अत्र भवन्ति। केचन नूतनाः अपि अंशाः तत्र तन्त्रदोषत्वेन तत्र आयुर्वेदविद्भिः तत्र प्रकटिताः सन्ति। तेषां विषये किञ्चित् पश्यामः। तत्र विषयः, संरचना, भाषा इति एतान् 3 अंशान् अथवा विषयं भाषाञ्च अभिव्याप्य विद्यमानाः तन्त्रदोषाः संख्यात्रयवन्तः। नाम 3 ये तन्त्रदोषाः भवन्ति तेषां विषये आदौ पश्यामः। दुष्प्रणीतम् इति प्रथमः तन्त्रदोषः। विषयदृष्ट्या दुष्प्रणीतं, संरचनादृष्ट्या दुष्प्रणीतं, भाषादृष्ट्या अपि दुष्प्रणीतं। प्रस्तावना, उपसंहारः, विषयक्रमः इत्येतेषु सर्वेषु यदि अव्यवस्था अस्ति तर्हि दुष्प्रणीतम् इति। नाम सामान्यभावना उत्पद्यते, गभीरतया पठनमपि नापेक्षितं। नैके मुद्रणदोषाः, तत्र
तस्य पुस्तकस्य स्वरूपमपि सम्यक् नास्ति इत्येवं यः प्रभावः तत्र ग्रन्थेन अथवा तेन शास्त्रग्रन्थेन जन्यते सोऽपि तत्र समीचीनः यदि न स्यात् तत्र दुष्प्रभावः यदि भवति दर्शनमात्रेणैव अत्र किम् अस्ति एवं किमर्थमस्ति इति भावः यद्युदेति तद् दुष्प्रणीतम् इत्युच्यते। अनन्तरम् अतिविस्तृतम् इति तन्नाम इदं भाषादृष्ट्या विषयदृष्ट्या भवितुमर्हति। तत्र आवश्यकसीमाम् अतिक्रम्य अतिलङ्घ्य अत्यधिकः विषयः अर्थबहुलम् इति तन्त्रगुणः नाम पुष्कल अर्थाः तत्र प्रकटिताः इति भावः यावता आगच्छति तत्र स्थगनीयं तदतिरिच्य तत्र नैके यथा पूर्वमुक्तं प्रसङ्गादागतानपि अंशान् वदन् तत्र ग्रन्थगौरवं न आपादयेत्। तद्विषये नाम तद्विषये तत्र बैलेन्स् इत्येतत् प्राप्तव्यं। तन्नाम अर्थबहुलं भवेत् किन्तु अतिविस्तृतं न भवेत्। अर्थबहुलम् इति यावत् तन्त्रगुणः, अर्थबहुलम् इति सीमानम् अतिक्रम्य गच्छति चेत् अतिविस्तृतम् इति दोषः भवति विषयदृष्ट्यापि भाषादृष्ट्यापि इदम् अन्वेति। नाम पञ्चभिः वाक्यैः यद् बोधयितुं शक्यते भाषां यदि वर्धयति तर्हि सा भाषागततन्त्रदोषत्वेनापि परिगणयितुं शक्यते, विषयगततन्त्रदोषत्वेनापि परिगणयितुं शक्यते। अस्यैव विरुद्धम् अतिसंक्षिप्तम् इति तन्नाम अत्यल्पविवरणेन विषयः अस्पष्टः सन्दिग्धः वा भवति, विषयपूर्णः न भवति चेत् स अतिसंक्षिप्तम् इति। अत्रापि विषयदृष्ट्यापि भाषादृष्ट्यापि अयं तन्त्रदोषः भवितुमर्हति इत्येवं त्रयः तन्त्रदोषाः तत्र समानाः भवन्ति विषयः भाषा संरचना इत्यादि दृष्ट्या। किञ्च भाषादृष्ट्या एव तत्र विषयदृष्ट्या पश्यामः, विषयदृष्ट्या 7 तन्त्रदोषाः अत्र सूचिताः सन्ति। विरुद्धम् इति एकः तन्त्रदोषः, परस्परविरोधिनः सिद्धान्ताः प्रस्तूयन्ते चेत् विरुद्धम् इत्युच्यते। एव मूलसिद्धान्तः तद्विरोधः तद्व्याघातः, किञ्च पूर्वोत्तरक्रमेष्वेव तत्र स्वस्यैव पादयोः परश्वाघातः इव कुठाराघातः इव न भवेत्, अतः विरुद्धम् इत्युच्यते। विषयः तथा न प्रस्तोतव्यः। किञ्च सन्दिग्धार्थम् अस्पष्टार्थाः भ्रमजनकाः अनिश्चिताः वा विचाराः यदि क्रियन्ते तद् सन्दिग्धार्थम् इति वक्तुं शक्नुमः विषयदृष्ट्या। किञ्च पुनरुक्तमिति अयमपि विषयदृष्ट्या एव तन्त्रदोषः भवति। एकस्यैव विषयस्य पुनः पुनः निरूपणं क्रियते। निष्प्रमाणकम् इति एतद् तन्त्रगुणस्य स्वाधारस्य विरुद्धं भवति। स्वाधारम् इति कश्चन तन्त्रगुणः प्रस्तुतः, तद्विरुद्धं निष्प्रमाणकम् इति प्रमाणं वा आधारः वा विवेचनं वा यदि न प्रस्तूयते तद् निष्प्रमाणकं विषयगतः तन्त्रदोषः अयम् इति स्पष्टमेव ज्ञायते। अप्रयोजनं काकस्य कतिवा दन्ताः इतिवत् विषयाः न प्रस्तोतव्या। प्रासङ्गिकाः अप्रासङ्गिकाः समाजे तत्र प्रयोजनं न जनयन्ति तादृशाः विषयाः न प्रस्तोतव्याः। ग्रन्थस्य किञ्चित् प्रयोजनं स्यात् ग्रन्थस्य तद् वक्तव्यमपि तद् दर्शनीयमपि। अत्र अनेन किं प्रयोजनं जायते इति आदौ एव वक्तव्यं। वयं स्मरामः अधिकरणतन्त्रयुक्त्यां तत्र इदं शास्त्रम् एवम् एतं विषयम् अधिकृत्य इदं शास्त्रं प्रणीयते इति आरम्भे एव सङ्कल्पनीयम्। यमर्थम् अधिकृत्य उच्यते तदधिकरणम् इति उच्यते। तस्मिन् अधिकरणे एव प्रयोजनादिकमपि यदि विनिवेश्यते, प्रयोजनं स्यात्, यदि न उच्यते तेनापि जनानां तत्र पठनप्रवृत्तिर्न स्यात्। किञ्च प्रयोजनम् अन्तरा एव किञ्चित् वाक्यसमूहम् अध्यायसमूहं रचयति चेदपि तत्र विषयस्य हानिः विषयदृष्ट्या अयं तन्त्रदोषः। असमाप्तार्थम् इत्यपि कश्चन विषयः सम्यगेव अस्ति, सम्यक् निरूप्यमाणः अस्ति, तावता तैलं समाप्तं, यावत् तैलं तावत् पुराणम् इत्युक्तप्रकारेण यदि विषयः तत्र अपरिपूर्णतया त्यज्यते
नाम ग्रन्थः पूर्णः इति उक्त्वा प्रकाश्यते, किञ्च विषयाः न परिपूर्णाः। अकस्मात् यदि विषयस्य अब्रप्ट् कम्प्लीशन् इति उच्यते, अकस्मात् समाप्तिः, सोऽपि विषयदृष्ट्या अयं दोषः तन्त्रदोषः भवति। व्याहतं पूर्वोत्तरवाक्यैः पूर्वोत्तरवाक्यानां परस्परविरुद्धता व्याहतमिति, तादृशः विषयः समीचीनः न भवति, सोऽयमपि तन्त्रदोषः। किञ्च संरचनादृष्ट्या असङ्गतार्थम् इत्युच्यते, तत्र विषयाणां परस्परसम्बन्धः यदि न दृश्यते, सूत्राणि प्रकरणानि च यत्किञ्चित् असम्बद्धान् विषयान् यदि प्रलपन्ति तर्हि असङ्गतार्थतन्त्रदोषदूषिताः भवन्ति तादृशाः ग्रन्थाः। किञ्च भिन्नक्रमं पूर्वोक्तविषयक्रमः न अनुस्रियते तर्हि संरचनादोषः अयं भवति। अन्ते च भाषादृष्ट्या त्रयः तन्त्रदोषाः प्रकटिताः सन्ति आचार्यैः। तत्र अप्रसिद्धशब्दम् इति, पूर्वत्रापि तन्त्रगुणेषु तत्र अकष्टशब्दम् इत्युक्तम्। अत्र अप्रसिद्धशब्दम्, अकष्टशब्दं तन्त्रगुणः, अप्रसिद्धशब्दमिति तन्त्रदोषः। अप्रचलिताः अल्पप्रसिद्धाः वा शब्दाः केवलं स्वपाण्डित्यप्रदर्शनाय यदि क्रियन्ते ते न तन्त्रगुणत्वेन न सः ग्रन्थः समीचीनः इति न परिगण्यते। असुखारोहि पदम् इत्यपि भाषादृष्ट्या उच्यते। उच्चारणदुष्कराः कर्णकठिनाः च शब्दाः यदि प्रयुज्यन्ते तत्रापि तत्र कानिचन कर्कशाक्षराणि भवन्ति खलु, कर्कशव्यञ्जनानि इति उच्यन्ते, तादृशवर्णघटितपदभूयिष्ठ ग्रन्थरचना अथवा भाषा तादृशी चेत् तद् असुखारोहि पदम् इत्युच्यते। तत्र टङ्ग् स्लिप् इत्येतद् बहुधा भवति, नाम वाक्स्खलनं तेन भवति। विषयप्रतिपादने यदि तत्र विषयः प्रतिपादनीयः तत्र पदान्यपि किञ्चित् ललितानि रचनीयानि, न तु असुखारोहि पदवत्तया ग्रन्थः रचनीयः इति। अन्तिमः भाषागतदोषः अनर्थकम् अपार्थकम् इति। अर्थहीनाः विपरीतार्थकाः शब्दाः वा वाक्यानि वा यदि प्रयुज्यन्ते तर्हि अपार्थकम् अनर्थकम् इत्यादि उच्यते। सूत्रविषयेपि, सूत्रस्य लक्षणविषयेपि वयं पश्यामः। तत्र अल्पाक्षरम् असन्दिग्धं सारवद्विशदोम अस्तोभमिति, तत्र स्तोभशब्दाः स्तोभाक्षराणि न प्रयोक्तव्यानि। तादृश ये केवलं स्थानपूरणार्थं शब्दाः वा वाक्यानि वा न प्रयोक्तव्याः, यदि प्रयुज्यते तर्हि अनर्थक अपार्थक तन्त्रदोषदूषितः अयं ग्रन्थः भवति। इत्येवम् एते तन्त्रगुणाः तन्त्रदोषाः अपि तत्र मनसि निधातव्याः शोधकर्तृभिः। यदि शोधकार्यं सम्पन्नं, ग्रन्थः अपि लिखितः, तर्हि ग्रन्थलेखनात् परं पुनः समर्पणात् पूर्वं परिशील्यते खलु। तत्सन्दर्भे एते तन्त्रगुणाः तन्त्रदोषाः मम ग्रन्थे शोधग्रन्थे वर्तन्ते उत न तर्हि जागरूकतया एतन् मनसि निधाय, डूस् एण्ड् डोण्ट्स् तन् मनसि निधाय तत्र परिष्कारः, मम ग्रन्थः तन्त्रगुणवान् वा, मम शोधग्रन्थः तन्त्रदोषरहितो वा इत्यादि अवश्यमेव परिशीलनं करणीयम्। एवं तन्त्रगुणतन्त्रदोषाः निरूपिताः। एवमेव तन्त्रयुक्तिसम्बद्धाः अन्येपि तादृशाः अंशाः सन्ति। तत्र विशिष्य आयुर्वेदसाहित्ये वयं द्रष्टुं शक्नुमः। तेषां केवलं नाम्ना संकीर्तनं क्रियते, यद्विषये श्रोतारः, अस्य व्याख्यानस्य श्रोतारः स्वयं तत्र अध्येतुं प्रभवन्ति। विशिष्य तत्र अष्टाङ्गहृदयस्योपरि विद्यमान अरुणदत्त सर्वाङ्गसुन्दरव्याख्यायां व्याख्या इत्यस्य 15 प्रकाराः, कथं विवरणं कर्तव्यं, व्याख्यानमिति काचित् तन्त्रयुक्तिः, तस्य अधिकविवरणं जिज्ञासमानानां 15 प्रकारिकाः व्याख्याः तत्र अवलोकयितुं शक्यन्ते। पुनः आश्रयः इति 20 प्रकाराः आश्रयस्य भवन्ति। वाक्यशेषसदृश्याः युक्तयः, तासां विस्तारः, तत्र अर्थसङ्केतः कर्तुं शक्यते इति पूर्वमुक्तं खलु। अर्थापत्तिः वाक्यशेषः इत्येतद्वारा एवम् आश्रयः इति
योऽयम् अंशः विंशतिप्रकारकः तमेव अर्थं वर्धयति, तमेव अंशं वर्धयति, तामेव युक्तिं प्रपञ्चयति। किञ्चित् कल्पना इति ऊहः इति ऊहकरणार्थं सप्तप्रकाराः भवन्ति। ताच्छील्यमिति तत्र मुख्यार्थः गौणार्थः इति भवति। गौणार्थः कथं तत्र स्रष्टुं शक्यः इति तदर्थं नैके प्रकाराः, प्रायः 17 प्रकाराः उपलभ्यन्ते। तत् ताच्छील्यम् इत्युच्यते। एवं एते अंशाः अस्माभिः द्रष्टुं शक्यन्ते। तन्त्रयुक्ति तन्त्रदोष व्याख्या आश्रय कल्पना ताच्छील्यादयः अंशाः इति तन्त्रयुक्तिसाहित्यमेव विशालरूपेण वर्तते। यदि एते सर्वेपि अंशाः यदि परिशीलयितुं न शक्याः, न्यूनातिन्यूनं 32 तन्त्रयुक्तयः वा सलक्षणं सोदाहरणम् आत्मसात् कर्तव्याः। ये शोधकार्यं भारतीयज्ञानपरम्परायां ये शोधकार्यं कर्तुम् इच्छन्ति तेषां तन्त्रयुक्तिद्वारा योग्यतासम्पादनम् अवश्यमेव कर्तव्यं। तदनन्तरमेव तेषां तत्र अधिकारो भवितुमर्हति इत्येतत् तन्त्रयुक्तीनाम् अत्यन्तं वैज्ञानिकस्वरूपेणैव सर्वैः अपि तत्र अङ्गीक्रियते इति द्रष्टुं शक्यते।